नमस्कार ईरस मान जब को बोलते हैं संक्षेप और आमाया ओम श्री गुरु ब्योला महा ओम तपस्वाद्याय निरदम तपस्वी वाग्विदाम वरम नारदम परिपप्रच्छा वामी के मुड़ी पुंगवम कौन बस में सांप्रदम लोगे गुणवान कष्टमीर्यवान दर्पण्यस्त सत्यवाक्यो हृदव्रतः चारित्रेण च को युक्तः सर्वभूते विद्वान् विद्वाङ्काशमर्दश्च कस्यैकप्रियदर्शनः आत्मवान् कोजितक्रोधो द्युतिमान्कोणसूयगः कस्य विभ्यतिदेवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतुमहलं हिमे महर्षेत्वं समर्थो

बुद्धिमान् नीतिमाग्वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलां सो महाबाहुः कम्बुग्रीवो महाहनुः महोरसो महेश्वासो गूढचतुर्विं नमः राजानुभाव सुराः श्रील्लाटस्सु विक्रमः समः भक्ताङ्गः सिद्धवन्नःप्रतापवान् पीनवक्षाविशालाक्षो लक्ष्मीयवान् शुभलक्षणः दद्मन्यसद्य ज्ञान यशस्वीज्ञातार्पनिशून रक्षिता जीवलोकस्य परिरक्षिता रक्षिताश्वस्य धर्मस्य रक्षिता वेदवेदाङ्गतत्वज्ञो धनुर्वेदे च निश्चितः सर्वशास्त्रात् तत्त्वज्ञो विधिमान् विजिमानवान् सर्वलोकप्रियसाधुः आत्मा विचक्षणा सर्वदापद्भि सर्व सिंधु आर्यासमस्थव सदैक प्रियदर्शन सच सर्वोपेता कौसल्यानंदवर्धन समुद्रव गी धैर्यमा विषुना सर सौबीय सोमविदर्शन का सक्रोधे क्षमयाकृषि धनधैय समस्याए सत्य धर्म पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठश्रुतं प्रकृतीनां हितैरुक्तं प्रकृतिप्रियकामया यौवराज्ये संयोक्त ऐच्छत्प्रीत्या महीपतिः तस्याभिशेषाभार्याजैकैः पूर्वं दत्तवरा देवी वरणेन मया च विवासनं च रामस्य स सत्यवचनाद्राजा धर्मपाशेन संयुतः विवासयामा ससुतं रामं दसः प्रियं स सजकामवं वीरः सत्य सज कामपनं वीरः प्रतिज्ञामनुपालयन् पितचननिर्देशा कैकेय्याः प्रियकारान् तं भजन्तं प्रियो भ्राता लक्ष्मणो निजगाम्